सर्वेश्वरसिद्धा सिद्धि सर्वादिरुच्युतः विशाखपिरमीयात्मा सर्वयोगा विनिस्तुतः वसुर्वसुमना सत्य समात्मा सम्मिकस्समः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रू विश्वयोनि शुचिश्रवः अमृतशाश्वतस्थाणुर्वरायुर्महातपः सर्वगः सर्वविद्वानो विश्वज्ञेनो जनार्दनः वेदो वेदविद्याङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः भूपेन्द्रो वामनप्रांशो अतीन्द्रसङ्ग्रहः सर्वो धृतात्मा नियमो यमः वैद्यो वैद्यः सदा योगी वीरः माधवो मधुरेन्द्रियो महामायो महारामो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधृतिः अनिर्देश्य बहु श्रीमातमीयात्मा महादिः महेश्वासो महेश्वर्ता श्रीनिवासः सदापतिः अनिरुद्धसुरानन्दो गोविन्दो गोविताम्पतिः हरेर्तीर्थमनो हंसो सुवर्णो भुजगोत्तमः हिरण्यनाभस्तथा पद्मनाभः प्रजापतिः अमृत्युः सर्वदुःखिन्मा सुरारिः गुरुर्गुरुतमो दाम सत्य सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिर्गारतीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपाद आवर्तनो निवृत्तात्मा संवृतः सम्प्रवर्तनः अहं संवर्धको वह्निर्निरोधरणीधरः सुप्रसादा प्रसन्नात्मा विश्वजगद्विश्ववक्विभुः सत्कर्ता सद्गुणस्ता दुर्जन्तुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा सिद्धार्थसिद्धिसङ्कल्पसिद्धिदसिद्धिसाधनः वृषाली वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानस्त विविङ्गश्चुनिसागरः सूजो दुर्गरो वाग्मी महीन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा शिपिविष्टप्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशोर्भास्करद्युतिः अमृतांशोद्भवो भानुशशबिन्दुसुरेश्वरः औषधं जगतस्येतु सत्यधर्मापराक्रमः भूतभव्यगमननाथः पवनः पावनोदलः कामः कामकृत्कामो कामप्रदप्रभुः युगाधिकृत्युगामर्त्यो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रस्तनं तजे विष्णो विशिष्टशिष्टेष्ट शिखण्डी क्रोधः क्रोधकर्ता विश्वभावोर्महेश्वरः अच्युतः प्रतितः प्राणतो वासवानुजः अपाम्निद्रधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवा